ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिस्सीदसाधनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ नमो भगवते रुद्राय। ॐ श्रीमात्रे नमः। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः वसेम देवहितैयदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः वसेम देवहितैयदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्चस्करद्धिया वायुवस्वारश्मिपतयः मरीचात्मानो अद्रुहः देवेर्भुवनसूवरीः पुत्रवत्वायमे सुता महानाम्नीर्महामाणाः महसो महसस्वः देवेः पर्जन्यसूवरीः पुत्रवत्वायमे सुता अपास्नुष्टिमपारक्षः अपास्नुष्टिमपारघम् अपा आघ्रामपचावर्तिम् अपदेवीरितोहिता वज्रं देवीरजितागुश्च भुवनं देवसूवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशथ शिवानस्यन्तमा भवन्तु दिव्या आपवोषधयः सुमृडीका सरस्वती माते व्योमसन्दृशी स्मृतिप्रत्यक्षमैतिह्यम् अनुमानश्चतुष्टयम् एतैरादित्यमण्डलं सर्वैरेव विदास्यते सूर्यो मरीचिमादत्ते सर्वस्माद्भुवनादधि तस्यापाकविशेषेण स्मृतं कालविशेषणं न देवप्रभवात् काचितो अक्षय्या आस्यन्दते यदा तान्नद्योऽभिसमायन्ति सोरुस्सतेन निवर्तते एवं नानासमुत्थानाः कालाः संवत्सरगस्रिताः अनुशश्च महसश्च सर्वे समवयन्त्रितं सतैः सर्वैः समाविष्टः ऊरुः सन्न निवर्तते अधिसंवत्सरं विद्यातु तदेव लक्षणे अणुभिश्च महद्भिश्च समारूढप्रदृश्यते संवत्सरप्रत्यक्षेण नाधिसत्त्वप्रदृश्यते पटरो विक्लितपिङ्गः एतद्वरुणलक्षणं यत्रैतदुपदृश्यते सहस्रं तत्र नीयते एकगुंहि शिरो नानामुखे कृत्स्नं तदुतलक्षणम् उभयतः सप्तेन्द्रियाणि जल्पितन्त्वेव दिह्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति शुक्रन्ते अन्यद्यजतन्ते अन्यतो विषुरूपे अहनेद्यौरिवासि विश्वाहि माया अवसिस्वधावः भद्राते पूषन्निहरातिरस्त्विति नात्र भुवनं न पूषा न पसवः नादित्यः संवत्सर एव प्रत्यक्षेण प्रियतमं विद्यातु एतद्वै संवत्सरस्य प्रियतमगुं रूपं योऽस्य महानद्दौत्पस्यमानो भवति इदं पुण्यं कुरुष्वेति तमाहरणं दध्यातु।
साकञ्जानागुं सप्तदमाहुरेकजं षडुध्यमार्षयो देवजा इति तेषामिष्टानि विहितानि दामसः स्तात्रे रेजन्ते विकृतानि रूपशः को नु मर्या अमिदितः सखा सखायमब्रवीतु जहाको अस्मदीशते यस्तित्याज सखिविदगुं सखायं न तस्य वाच्यपि भागो अस्ति यदि गुं शृणोत्यलकगुं शृणोति न हि प्रवेद सुकृतस्य पन्दामिति ऋतुर्ऋतुनानुद्यमानः विननादाभिधावः षष्टिश्चत्रिगुंसकावल्गाः शुक्लकृष्णौ च साष्ठिकौ सारागवस्त्रैर्जरदक्षः वसन्तो वसुभिः सह संवत्सरस्य सवितुः प्रैषकृत्प्रथमस्मृतः अमुनादयतेत्यन्याणु अमोघुश्च परिरक्षतः एतावाच प्रयुज्यन्ते यत्रैतदुपदृश्यते एतदेव विजानीयातु प्रमाणं कालपर्यये विशेषणं तु वक्ष्यामः ऋतूनान्तन्निबोधत शुक्लवासा रुद्रगणः ग्रीष्मेणावर्तते सः निजहन् पृथिवीगुं सर्वां ज्योतिषा प्रतिख्येन सह विश्वरूपाणि वासागुंसि आदित्यानान्निबोधत संवत्सरेणं कर्मफलं वरुषाभिर्तदतागुं सः अदुःखो दुःखचक्षुरिव तद्मापीत इव दृश्यते शीतेन आव्यदयन्निव रुरुदक्ष इव दृश्यते ह्लादयते ज्वलतश्चैव श्याम्यतच्चाक्षचक्षुषि या वै प्रजा भृग्गुस्यन्ते संवत्सरात्ता भृग्गुस्यन्ते याः प्रतितिष्ठन्ति संवत्सरेताः प्रतितिष्ठन्ति वर्षाभ्य इत्यर्थः अक्षिदुःखोऽत्यतस्यैव विप्रसन्ने कनीनिके आङ्क्ते चाध्घनन्नास्ति ऋभूणान्तन्निबोधत कनकाभनिवासा गुंसि अहतारि निबोधत अन्नमस्रीतमुज्मीत अहं वो जीवनप्रदः एतावाच प्रयुज्यन्ते शरद्यत्रोपदृश्यते अभिधोन्वन्तो विघ्नन्त इव वातवन्तो मरुद्घनाः अमुतो जेतुमिषुमुखमिव सन्नद्धाः सह ददृशेः अपद्वस्तैर्वस्तिवर्णैरिव विशिखासक्कवर्धिनः अक्रुद्धस्य योष्यमाणस्य क्रुद्धस्येव लोहिनी हेमतच्चक्षुषे विद्यातु अक्ष्णयोः हक्षिपणोरिव दुर्भिक्षं देवलोकेषु मनूनामुदकं गृहे एतावाच प्रवदन्तीः वैद्युतो यान्ति शैशिरीः ता अग्निपवमाना अन्वैक्षत यः जीविकामपरिपश्यन्नु तस्यैषा भवति इहेह वस्वतपसः मरुतः सूर्यत्वचः शर्मसप्रदा आवृणे अतिताम्राणि वासागुंसि अस्ति वज्नि च तग्नि च विश्वे देवा विप्रहरन्ति अग्निजिह्वा असश्चत नैव देवो न मर्त्यः न राजा वरुणो विभुः नाग्निर्नेन्द्रो न पवमानः मातृकच्चन विद्यते दिव्यस्यैकादनुरार्त्निः पृथिव्यामपराश्रिता तस्येन्द्रो वम्रिरूपेण धनुर्ध्यामशनः स्वयं तदिन्द्रधनुरित्यज्यम् अभ्रवर्णेषु चक्षते एतदेव सह्योर्भार्हस्पत्यस्य एतद्रुद्रस्य धनुः रुद्रस्य त्वेव धनुरात्रिः शिरवुत्पिपेश सप्रवर्ग्यो भवतु तस्माद्ह्यः सप्रवर्ग्येण यज्ञेन यजते रुद्रस्य सचिरप्रतिदधाति नैनगुं रुद्र आरुको भवति य एवं वेद अत्योर्ध्वाक्षोतिरश्चातु
शिशिरप्रदुष्यते नैव रूपन्न वासागुंसि न चक्षुप्रतिदृश्यते अन्योन्यन्तु न हिग्गस्रातः सतस्तद्देवलक्षणं लोहितोऽक्षिशाशीर्ष्णिः सूर्यस्योदयनं प्रति त्वङ्करोषिण्यञ्जलिकां त्वङ्करोषि निजानुकामेऽन्यञ्जलिकाम् अमीवाचमुपासतामिति तस्मै सर्वऋतवो नमन्ते मर्यादाकरत्वात् प्रपुरोधाम् ब्राह्मण आप्नोति य एवं वेद स खलु संवत्सरयेतैः सेनानीभिः सह इन्द्राय सर्वान् कामान् अभिवहति सद्रप्सः तस्यैषा भवति अवद्रप्सो अगुं सुमतिमतिष्ठतु इयान कृष्णो दशभिः सहस्रैः आवत्तमिन्द्रः सच्याधमन्तम् उपस्नुहितं नृमणामदद्रामिति एतयैवेन्द्रः सलावृक्ष्या सह असुरान् परिवृश्यति पृथिव्यगुं सुमति तामन्ववस्थितः संवत्सरोऽधिवञ्च नैवं विदुषाचार्यान्ते वासिनौ अन्योन्यस्मै द्रुह्यातां यो द्रुह्यति प्रस्यते स्वर्गाल्लोकात् युत्ऋतुमण्डलानि सूर्यमण्डलान्याख्यायिकाः अदवोर्ध्वगुं सनिर्वचनाः आरोगो भ्राजपटरपतङ्गः स्वर्णरो ज्योतिषीमान् विभासः ते अस्मै सर्वे दिवमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति कस्यपोऽष्टमः समहामेरुन्न जहाति तस्यैषा भवति यत्ते शिल्पं कस्य परोचनावतु इन्द्रियावत् पुष्कलं चित्रभाणु यस्मिन् सूर्या अर्पिताः सप्तसाकं तस्मिन् राजानमदि विश्रयेममिति ते अस्मै सर्वे कश्यपा ज्योतिर्लभन्ते तान् सोमः कश्यपादधि निर्धमति प्रस्ताकर्मकृति वैवं प्राणो जीवानीन्द्रियजीवानि सप्तशीर्षण्या प्राणाः सूर्या इत्याचार्याः अपश्यमहमेताः सप्तसूर्या इति अपश्यमहमेतान् सप्तसूर्यानिति पञ्चकर्णो वास्यायनः सप्तकर्णश्च प्लाक्षिः अनुस्रविक एव नौकस्यप इति उभौ वेद इति न हि सेकुमिव महामेरुं गन्तुम् अपश्यमहमेतः सूर्यमण्डलं परिवर्तमानं गार्ह्यप्राणत्रातः गच्छन्तमहामेरुम् एकञ्च जहतं भ्राजपटपतङ्गानिहने तिष्ठन्नातपन्ति तस्मादिह तप्त्रितपाः अमुत्रेतरे तस्मादिह तप्त्रितपाः तेषामेषा भवति सप्तसूर्यादिवमनुप्रविष्टाः तानन्वेति पतिभिर्दक्षिणावानु ते अस्मै सर्वे घृतमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति सप्तद्विजः सूर्या इत्याचार्याः तेषामेषा भवति सप्तदिशो नाना सूर्याः सप्तहोताररुद्विजः देवा आदित्या ये सप्त तेभिः सोमाभिरक्षण इति तदप्याम्नायः दिग्भ्राज ऊर्ध्वोन् करोति एतयैवावृता सहस्रसूर्यताया इति वै सम्पायनः तस्यैषा भवति यद्ध्याव इन्द्रते शतगुं शतं भूमिः उत स्युः नत्वा वज्रं सहस्रगुं सूर्याः अनुनजातमष्टरोदसी इति नानालिङ्गत्वादूणान् नानासूर्यत्वम् अष्टौ तु व्यवसिता इति सूर्यमण्डलान्यष्ठातवोर्ध्वं तेषामेषा भवति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राध्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्थस्तु सश्चेति वेदमभ्रन्निविशते क्वायगुं संवत्सरोमिदः क्वाह क्वेयं देवरात्रि क्वमासा ऋतवश्रिताः अर्धमासा मुहूर्ताः निमेषास्तुष्टिभिः सह क्वेमा आपो निविशन्ते यदीतो यान्त्रि सम्प्रति काला अप्सु निविशन्ते आपः सूर्ये समाहिताः अभ्राण्यपप्रपद्यन्ते विद्युः सूर्ये समाहिता अनवर्णे इमे भूमिं इयञ्चासौ शरोदधीं किग्स्वितत्रान्तराभूतं
ये नेमे विदृते उभे ये नेमे विदृते उभे विष्णुना विदृते भूमि इति वत्सस्य वेदना इरावती देणुमतिः भूतं सूयवसनी मनुषेदसस्ये व्यष्टब्नाध्रोदसी विष्णवेते दादर्दपृथिवीमभितो मयूखैः किं तद्विष्णोर्बलमाहुः कादीप्तिः किं परायणम् एको यद्दारयद्देवः रेजति रोदसी उभे वाताद्विष्णोर्बलमाहुः अक्षराद्दीप्तिरुच्यते त्रिपदाद्दारयद्देवः यद्विष्णोरेकमुत्तमम् अग्नयो वायवश्चैव एतदस्य परायणं पृच्छामि त्वा परं मृत्युम् अवमं मध्यमं चतुं लोकं च पुण्यपापानाम् एतत्पृच्छामि सम्प्रति अमुमाहुः परं मृत्युम् पवमानन्तु मध्यमम् अग्निरेवावमो मृत्युः चन्द्रमाश्चतुरुच्यते अनाभोगाः परं मृत्युम् पापासय्यन्ति सर्वदा आभोगास्त्वेव सय्यन्ति यत्र पुण्यकृतो जनाः ततो मध्यममायन्ति चतुमग्निं च सम्प्रति पृच्छामि त्वा पापकृतः यत्र यातयते यमः त्वन्नस्तद्ब्रह्मन् प्रब्रूहि यदि वेत्तासतो गृहाणु कस्यपादिदिताः सूर्याः पापानिघ्नन्ति सर्वदा रोदस्योरन्तरदेशेषु तत्र न्यस्यन्ते वासवैः ते शरीरा प्रपद्यन्ते यदा पुण्यस्य कर्मणः अपान्यपादके शासः तत्र ते योनिजा जनाः मृत्वा पुनर्मृत्युमापद्यन्ते अध्यमानाः स्वकर्मभिः अशाधिकाकृमय इव ततः पूयन्ते वासवैः अपैतं मृत्युञ्जयति य एवं वेद स खल्वैवं विद्ब्राह्मणः दीर्घश्रुत्तमो भवति कस्य पश्यादिति सिद्धगमनः सिद्धागमनः तस्यैषा भवति आयस्मिन् सप्तवासवाः रोहन्ति पूर्व्यारुहः ऋषिर्ह दीर्घश्रुत्तमः इन्द्रस्य घर्मो अधितिरिति कस्य पप्पस्य को भवति यः सर्वं परिपश्यतीति सौक्ष्म्यातु अदाग्नेरष्टपुरुषस्य तस्यैषा भवति अग्नेनय सुपदाराये अस्मान् विश्वानि देववयुनानि विद्वान् ययोद्यस्मज्जुहुरानमेनः भूयिष्ठान्ते नमवुक्त्यं विदेमेति अग्निश्च जातवेदाः सहोजा अजिरा प्रभुः वैश्वानरो नर्यापाश्च पङ्क्तिरादाश्च सप्तमः विसर्पेवाष्टमोऽग्नीनाम् एतेष्ठौ वसवः क्षिता इति यदद्देवाग्नेरश्चिर्वर्णविशेषाः नीलाशिश्च पीतकाश्चिश्चेति अदवायोरेकादशपुरुषस्यैकादशस्त्रीकस्य प्रभ्राजमाना व्यवदाताः याश्च वासुकिवैद्युताः रजताः परुषा श्यामाः कपिला अतिलोहिताः ऊर्ध्वा औपतन्ताश्च वैद्युत इत्येकादश नैनं वैद्युतो हि नस्ति य एवं वेद स होवाच व्यासपाराशिर्यः विद्युद्वदमेवाहं मृत्युमैच्छमिति न त्वकामगुं हन्ति य एवं वेद अदगन्धर्वगणाः स्वानभ्राटु अङ्गारिर्बम्बारिः अस्तस्सु हस्तः वृषाणुर्विश्वावसुः मूर्धन्वान् सूर्यवच्चाः कृतरित्येकादश गन्धर्वगणाः देवाश्च महादेवाः रश्मयश्च देवागरगिरः नैनङ्गरो हि नस्ति एवं वेद गौरीमिमाय सलिलानि तक्षते एकपदी द्विपदी चतुष्पदी अष्टापदी नवपदी बभूषी सहस्राक्षरा परमे व्योमन्निति वाचो विशेषणम् अथ निगतव्याख्याताः ताननुक्रमिष्यामः वराहवस्वतपसः विद्युन्महसो धूपयः स्वापयो गृहमेधाश्चेत्येते ये चेमेशिमि विद्विषः पर्जन्याः सप्त पृथिवीमभिवर्षन्ति
वृष्टिभिरितिं एतयैव विभक्तिविपरीताहं एतयैव विभक्तिविपरीताः सप्तभिर्वातैरुदीरिताः अमून् लोकानभिवर्षन्ति तेषामेषा भवति समानमेतदुदकम् उच्चैत्यवचाहभिः भूमिं पर्जन्याजिन्वन्ति दिवं जिन्वन्त्यग्नय इति यदक्षरं भूतकृतं विश्वे देवा उपासते महर्षिमस्य गोप्तारं जमदग्निमकुर्वते जमदग्निराप्यायते छन्दोभिश्चतुरुत्तरैः राज्ञः सोमस्य तृप्तासः ब्रह्मणा वीर्यावता शिवान प्रदिशो दिशः तच्चयोरावृणीमहे गातुयज्ञाय गातुयज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्त्वद्विपदे चञ्चतुष्पदे सोमप असोमप इति निगतव्याख्याताः सहस्रवृदयं भूमिः परं व्योम सहस्रवृतो अश्विना भुज्यूना सत्यां विश्वस्य जगतस्पति जाया भूमिः पतिर्व्योमा मिथुनन्ता अतुर्यदुः पुत्रो बृहस्पतिरुद्रः सरमा इति स्त्रीपुमं शुक्रं वा मन्यद्यजतं वा मन्यतु विषुरूपे अहनेद्यौरिवस्तः विश्वायिमाया अवदस्वदावन्तौ भद्रा वां पोषणा विहरातिरस्तु वासात्यौ चित्रौ जगतो निदानौ द्यावा भूमि शरदः सगुं सखायौ तावस्विनारा सभा आस्वाहवं मे सुबस्पति आगतगुं सूर्यया सह तिग्रोहबुज्झुमस्विनोदमेघे रयन्न कश्चिन्ममृवाम् अवाहाः तमोहतुर्नौभिरा आत्मन्वतेभिः अन्तरिक्षप्रभोदकाभिः तिस्रः क्षपस्त्रिरः तिव्रजद्भिः नासत्यावुज्जुमोहतु पतङ्गैः समुद्रस्य तन्वन्नार्द्रस्य पारे त्रिभिरतैः शतपद्भिः षडश्वैः सवितारं वितन्वन्तम् अनुबध्नाति साम्बरः आपपूरुषम्बरश्चैव सवितारे पशो भवतु त्रिगुं सुतृप्तं विदित्वैव बहुसोमगिरं वसीम् अन्वेतु तुग्रो वक्रियान्तम् आयसूयान् सोमतृप्सुषु ससङ्ग्रामस्तमोऽध्योत्योतः वाचोघाप्यपाति ततु ततद्गोविस्तवात्येत्यन्ये रक्षसारन्विताश्च ये अन्वेति परिवृत्यास्तः एवमेतौस्तौ अश्विनां ते एतेऽध्युपृथिव्योः अहरहर्गर्भं ददाथे तयोरेतौ वस्सावहोरात्रे पृथिव्या अहः दिवो रात्रिः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वस्सौ अग्निश्चादित्यश्च रात्रेर्वस्सः श्वेत आदित्यः अन्योऽग्निः ताम्रो अरुणः ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वस्सौ पुत्रश्च वैद्युतश्च अग्नेर्वृत्रः वैद्युत आदित्यश्च वैद्युत आदित्यस्य ता अविसृष्टौ दम्पती एव भवतः तयोरेतौ वस्सौ उष्मा च नीहारश्च पुत्रस्योष्मा वैद्युतस्य नीहारः तौ तावेव प्रतिपद्येते सेयगुं रात्रि गर्भिणी पुत्रेण संवसति तस्या वा एतदुल्भणं यद्रात्रौ रश्मयः यदा गोर्गर्भिण्या उल्भणम् एवमेतस्या उल्भणं प्रजयिष्णुप्रजया च पशुभिश्च भवति एवं वेद एतमुद्यन्तमपि यन्तञ्चेति आदित्यः पुण्यस्य वत्सः अध पवित्राङ्गिरसः पवित्रवन्तः परिवाजमासते पितैषां प्रत्नो अभिरक्षति व्रतं महःसमुद्रं वरुणस्तिरोधते धीरायिच्छे कुरुद्धनुरेश्वारभं पवित्रन्ते विततं ब्रह्मणस्पते प्रभुर्गात्राणि पर्येषि विश्वतः अतप्ततनोर्नतदामो अश्नुते श्रुता स यद्वहन्तस्तः समासतां ब्रह्मादेवानाम्
असतः सद्येततक्षुः ऋषयः सप्त्रात्रिश्च यतु सर्वे त्रयो अगस्त्यश्च नक्षत्रैः सङ्कृतो वसन्नु अथ सवितस्यावास्वस्यावर्तिकामस्याम् अमीयरुक्षा निहता स उच्चां नक्तं ददृशे कृहचिद्दिवेयुः अतब्दानि वरुणस्यौरतानि विशिकाशश्चन्द्रमा नक्षत्रमेसीम् तस्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयातु तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वदा तमं तुरम्भगस्य धीमहि अपागूहततवितातृभीनुं सर्वान् दिवो अन्दसः नक्तन्तान्यभवन्दृशे अस्त्वस्ना सम्भविष्यामः नाम नामैव नाम मे न पुगुंसकम्पुमाग्यस्त्रस्मि स्थावरोऽस्म्यदजङ्गमः यजेहि क्षियष्टाहे च मया भूतान्ययक्षतां पशवो मम भूतानि अनुवन्द्योऽस्म्यहं विभुः श्रियः सतीः तावुमे पुगुंस आहुः पश्य दक्षान्वान्न विचेतदन्तः कविर्यपुत्रः स इमाचिकेतां यस्ताविजानाः सवितुः पिता सतु अन्धो मणिमविन्दतु तमनङ्गुलिरावयतु अग्रीवप्रत्यमुञ्चतु तमजिह्वा असश्चताम् ऊर्ध्वमूलमवाक्चाकं वृक्षयो वेद सम्प्रति न स जातु जनः सद्दध्यातु मृत्युर्मामारयादितिः अजितगुं रुदितं गीतं वीणापनवलासितं मृतं जीवं च यत्किञ्चितु अङ्गानि स्नेव विद्धि ततु अतृष्यगतृष्य ध्यायतु अस्माज्जाता मे विदुचरन्नु पुत्रो निर्वृत्या वै देहः अचेतायश्च चेतनः सतं मणिमविन्दतु सोऽनङ्गुलिरावयतु स्वग्रीवप्रत्यमुञ्चतु सोजिह्वौ असश्चतां नैतमृषिं विदित्वा नगरं प्रविशेतु यदि प्रविशेतु विदौ चरित्वा प्रविशेतु तत्सम्भवस्यौरतम् आतमग्नेरदन्तिष्ठाम् एका आस्वमेकयोजनम् एकचक्रमेकधुरं वादद्राजिगतिं विभो न रिष्यति नौ व्यधते नास्याक्षो यातु सज्जति यच्वेतान् रोहितागुश्चाग्नेः तदे युक्त्वादितिष्ठति एकया च दशभिश्च स्वभूते द्वाभ्यामिष्ठये विगुंसत्या च त्रिशभिश्च वहसे त्रिगुंसता च नुयुद्धिर्वाय विहता विमुञ्चाम् आतनुष्व प्रतनुष्व उद्दमाधमसन्धमाम् आदित्ये चन्द्रवर्णानां गर्भमादेहि यः पुमानं यतः सिक्तगुं सूर्यगतं चन्द्रमसेरसंकृतिं वारादञ्जनयाग्रेऽग्निं ययेको रुद्रवुच्यते असङ्ख्याता सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधताम् आमन्द्रैरिन्द्रहरिभिः याहि मयूररोमभिः मात्वा केचिन्निये मुरिन्नपासिनः ददन्वेवता इह मामन्द्रैरिन्द्रहरिभिः यामि मयूररोमभिः मामा केचिन्निये मुरिन्नपासिनः निदन्वेवताम् इमीम् अनुभिश्च महद्भिश्च निगृह्वैरसमायुतैः कालैर्हरित्वमापन्नैः इन्द्रायाहि सहस्रयुको अग्निर्विभ्राष्टिवसनः वायुस्वेतसिकदृकः संवत्सरो विषुवर्णैः नित्यास्तेऽनुचरास्तव सुब्रह्मण्योगुं सुब्रह्मण्योगुं सुब्रह्मण्यो इन्द्रागच्छ हरिव आगच्छ मेधातिथेः मेषवृषणस्वस्य मेने गौरावस्कन्दिन्नहल्यायै जारां कौशिकब्राह्मणगौतमब्रुवाणाम् अरुणास्वायिहागताः वसवपृथिवीक्षितः अस्तौ दिग्वाससोऽग्नयः अग्निश्च जातवेदाश्चेत्येते ताम्रास्वास्ताम्ररथाः ताम्रवर्णा आस्तदाश्रिताः दण्डहस्ता आख्यादग्धतः इतो रुद्र आपराङ्गताः उक्तग्रस्तानं प्रमाणं च पुरयितां बृहस्पतिश्च सविता च विश्वरूपैरिहागतां तदेनोदकवर्त्मनां
अप्सुसा इति तद्वयोः उक्तो वेशो वासागुंसशां कालावयवानामृतप्रतीज्यां वासात्या इत्यस्विनोः कोऽन्तरिक्षे शब्दं करोतीति वासिष्ठो रोहिणो मीमाहुंसां चक्रे तस्यैषा भवति वास्त्रेव विद्युतिति ब्रह्मण उदरणमसि ब्रह्मण उदैरणमसि ब्रह्मण आस्तरणमसि ब्रह्मण उपस्तरणमसि अष्टयोनीमष्टपुत्राम् अष्टपत्नीमिमां महीम् अहं वेद न मे मृत्युः न च मृत्युरगाहरतु अष्टयोन्यष्टपुत्रम् अष्टपदिदमन्तरिक्षम् अहं वेद न मे मृत्युः न च मृत्युरगाहरतु अष्टयोनीमष्टपुत्राम् अष्टपत्नीममोन्दिवम् अहं वेद न मे मृत्युः न च मृत्युरगाहरतु सोत्रमाणं महीमूषु अदितिर्द्यौरदितिरन्तरिक्षम् अदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजनाः अदितिर्जातमदितिर्जनित्वम् अष्टौ पुत्रासो अदितेः ये जातास्तन्वः परीं देवाम् वप्रैः सप्तभिः परामार्ताण्डमास्यतु सप्तभिः पुत्रैरदितिः उपप्रैर्पूर्यं युगं प्रजायै मृत्यवे ततु परामार्ताण्डमाभरदिति ताननुक्रमिष्यामः मित्रश्च वरुणश्च धाता च आर्यमा च अगुंसश्च भगश्च इन्द्रश्च विवस्वाग्श्चेत्ये हिरण्यगर्भो हगुंसः सुशिषतु ब्रह्मजज्ञानं तदित्पदमिति गर्भप्राजापत्यः अथ पुरुषः सप्तपुरुषः योऽसौ तपन्नुदेति स सर्वेषां भूतानां प्राणानादायोदेति मामे प्रजायामापसूनां माम प्राणानादायोदगाः असौ योऽस्तमेति स सर्वेषां भूतानां प्राणानादायास्तमेति मामे प्रजायामापसूनां माम प्राणानादायास्तङ्गाः असौ य आपूर्यति स सर्वेषां भूतानां प्राणैरापूर्यति मामे प्रजायामापसूनां माम प्राणैरापूरिष्टाः असौ योपक्षीयति स सर्वेषां भूतानां प्राणैरपक्षीयति मामे प्रजायामापसूनां माम प्राणैरपक्षेष्ठाः अमूनि नक्षत्राणि सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सोऽसर्पन्ति च मामे प्रजायामापसूनां माम प्राणैरपप्रसृपतमोऽसृपताम् इमे मासाश्चार्धमासाश्च सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सोऽसर्पन्ति च मामे प्रजायामापसूनां माम प्राणैरपप्रसुपमोऽसृपताम् इम ऋतवः सर्वेषां भूतानां प्राणैरपप्रसर्पन्ति सोऽसर्पन्ति च मामे प्रजायामापसूनां माम प्राणैरपप्रसुपतमोऽसृपताम् अयगुं संवत्सरः सर्वेषां भूतानां प्राणैरपप्रसर्पति सोऽसर्पति च मामे प्रजायामापसूनां माम प्राणैरपप्रसृपमोऽसृपाम् इदमहः सर्वेषां भूतानां प्राणैरपप्रसर्पति सोऽसर्पति च मामे प्रजायामापसूनां माम प्राणैरपप्रसृपमोऽसृपाम् इयगुं रात्रिः सर्वेषां भूतानां प्राणैरपप्रसर्पति सोऽसर्पति च मामे प्रजायामापसूनां माम प्राणैरपप्रसृपमोऽसृपाम् यो ॐ भूर्भुवस्वः एतद्वोमिदुनं मानो मिदुनगुं रेढ्वम् अदादित्यस्याष्टपुरुषस्य वसूनामादित्यानागुस्थाने स्वदेशसाभाणीं रुद्राणामादित्यानागुस्थाने स्वदेशसाभाणीं आदित्यानामादित्यानागुस्थाने स्वदेशसाभाणीं सताहुं सत्यानाम् आदित्यानागुस्थाने स्वदेशसाभाणीम् अभिदोन्वतामभिघ्नतां वातवतां मरुताम्
आदित्यानागस्ताने स्वतेहसा भाणीं ऋभूणामादित्यानागस्ताने स्वतेहसा भाणीं विश्वेशान् देवानाम् आदित्यानागस्ताने स्वतेहसा भाणीं संवत्सरस्य सवितुः आदित्यस्य स्थाने स्वतेहसा भाणीं ॐ भूर्भुवस्वः तस्मयो वो मिथुनं मानो मिथुनगुं रेढ्वम् आरोगस्य स्थाने स्वतेहसा भाणीं भ्राजस्य स्थाने स्वतेहसा भाणीं पटरस्य स्थाने स्वतेहसा भाणीं पतङ्गस्य स्थाने स्वतेहसा भाणीं स्वर्णरस्य स्थाने स्वतेहसा भाणीं ज्योतिषीमतस्य स्थाने स्वतेहसा भाणीं विभासस्य स्थाने स्वतेहसा भाणीं कश्यपस्य स्थाने स्वतेहसा भाणीं ॐ भूर्भुवस्वः आपो वो मिथुनं मानो मिथुनगुं रेढ्वम् अदवायोरेकादशपुरुषस्यैकादशस्त्रीकस्यां प्रव्राजमानानागुं रुद्रानागस्थाने स्वतेहसा भाणीं युवदातानागुं रुद्रानागस्थाने स्वतेहसा भाणीं वासुकि वैद्युतानागुं रुद्रानागस्थाने स्वतेहसा भाणीं रजतानागुं रुद्रानागस्थाने स्वतेहसा भाणीं परुषानागुं रुद्रानागस्थाने स्वतेहसा भाणीं श्यामानागुं रुद्रानागस्थाने स्वतेहसा भाणीं कपिलानागुं रुद्रानागस्थाने स्वतेहसा भाणीं अतिलोहितानागुं रुद्रानागस्थाने स्वतेहसा भाणीं ऊर्ध्वानागुं रुद्रानागस्थाने स्वतेहसा भाणीं अवतन्तानागुं रुद्रानागस्थाने स्वतेहसा भाणीं वैद्युतानागुं रुद्रानागस्थाने स्वतेहसा भाणीं प्रव्राजमानीनागुं रुद्रानीनागस्थाने स्वतेहसा भाणीं युवदातीनागुं रुद्रानीनागस्थाने स्वतेहसा भाणीं वासुकि वैद्युतीनागुं रुद्रानीनागस्थाने स्वतेहसा भाणीं रजतानागुं रुद्रानीनागस्थाने स्वतेहसा भाणीं परुषानागुं रुद्रानीनागस्थाने स्वतेहसा भाणीं श्यामानागुं रुद्रानीनागस्थाने स्वतेहसा भाणीं कपिलानागुं रुद्रानीनागस्थाने स्वतेहसा भाणीं अतिलोहितीनागुं रुद्रानीनागस्थाने स्वतेहसा भाणीं ऊर्ध्वानागुं रुद्रानीनागस्थाने स्वतेहसा भाणीं अवपतन्तीनागुं रुद्रानीनागस्थाने स्वतेहसा भाणीं वैद्युतीनागुं रुद्रानीनागस्थाने स्वतेहसा भाणीं ॐ भूर्भुवस्वः रूपाणि वो मिथुनं मानो मिथुनगुं रेढ्वम् अदाग्नेरष्टपुरुषस्याम् अग्नेः पूर्वदिश्यस्य स्थाने स्वतेहसा भाणीं जातवेदस उपदिश्यस्य स्थाने स्वतेहसा भाणीं सहोजसो दक्षिणदिश्यस्य स्थाने स्वतेहसा भाणीं अजिरा प्रभवदिश्यस्य स्थाने स्वतेहसा भाणीं वैश्वानरस्यापरदिश्यस्य स्थाने स्वतेहसा भाणीं नर्यापसोपदिश्यस्य स्थाने स्वतेहसा भाणीं पंक्तिरादसवदग्दिश्यस्य स्थाने स्वतेहसा भाणीं विसर्पिन उपदिश्यस्य स्थाने स्वतेहसा भाणीं ॐ भूर्भुवस्वः दिशो वो मिथुनं मानो मिथुनगुं रेढ्वम् दक्षिणपूर्वस्यां दिशि विसर्पी नरकः तस्मान्नः परिपाहि दक्षिणापरस्यां दिश्य विसर्पी नरकः तस्मान्नः परिपाहि उत्तरपूर्वस्यां दिशि विषादी नरकः तस्मान्नः परिपाहि उत्तरापरस्यां दिश्य विषादी नरकः तस्मान्नः परिपाहि आयस्मिन् सप्तवासवा इन्द्रियाणि च तक्रतवित्येते इन्द्रघोषावो वसुभिः पुरस्तादुपददतां मनोजवसो वप्युत्रभिर्दक्षिणत उपददतां प्रचेतावो रुद्रैः पश्चादुपददतां विश्वकर्मा व आदित्यैरुत्तरत उपददतां त्वष्टावो रूपैरुपरिष्टादुपददतां संज्ञानं वः पश्चादितिम् आदित्यः सर्वोऽग्निपृथिव्यां वायुरन्तरिक्षे सूर्यो दिवि चन्द्रमा दिक्षु नक्षत्राणि स्वलोके एवा ह्यग्ने एवा हि वायो एवा हि इन्द्रम् एवा हि पूषन् एवा हि देवाः आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सह सञ्चस्करद्धियां वायुवस्वारश्मिपतयः मरीच्यात्मानो अद्रुहः देवेर्भुवनसो वरीः पुत्रवत्वायमे सुतां महानाम्नीर्महामानाः महसो महसस्वः देवे पर्जन्यसो वरीः
पुत्रवत्वाय मे सुताम् अपास्नुष्णिमपारक्षः अपास्नुष्णिमपारघम् अपा आघ्रामपचावर्तिम् अपदेवीरितोहिताम् वज्रं देवीरजितागुश्चाम् भुवनं देवसूवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशताम् भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः वसेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु केतवो अरुणासश्चा ऋषयो वातरसेनाः प्रतिष्ठागुंसतदाहि समाहितासो सहस्रदायसं शिवानस्यन्तमा भवन्तु दिव्या आपवोषदयः सुमृडीका सरस्वती माते व्योमसन्दृशी योपां पुष्पं वेधां पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति यो अग्नेरायतनं वेदाम् आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायोरायतनं वेदाम् आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपत आयतनं वेदाम् आयतनवान् भवति आपो वा अमुष्यतपत आयतनम् आयतनवान् भवति एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेदाम् आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेदाम् आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेदाम् आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेदाम् आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेदां योऽप्सुनावं प्रतिष्ठितां वेदां प्रत्येव तिष्ठति इमे वै लोका अप्सु प्रतिष्ठिताः तदेशाभ्यनोक्ताम् अपागुं रसमुदयगुं सन्नु सूर्ये शुक्रगुं समावृतम् अपागुं रसस्य यो रसः तं वो गृह्णाम्युत्युममिति इमे वै लोका अपागुं रसः ते बुस्मिन्नादित्ये समावृताः जानुदग्निमुत्तरवेदीं खात्वा अपां पूरयित्वा गुल्पदग्नं पुष्करपर्णये पुष्करदण्डये पुष्करशसग्रस्तेर्यां तस्मिन् विहायसे अग्निं प्रणीयोपसमाधायां ब्रह्मवादिनो वदन्ति कस्मात् प्रणीतेयमग्निश्चीयते सा प्रणीतेयमप्सह्ययञ्चीयते असौ भुवनेऽप्यनाहिताग्निरेताः तमभितयेता अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अदो आहुः सर्वेषु यज्ञक्रतुस्विति एतद्दस्म वा आहुस्यण्ढिराः
कमग्निञ्चिनुते सत्रियमग्निञ्चिन्वाणः संवत्सरं प्रत्यक्षेण कमग्निञ्चिनुते सावित्रमग्निञ्चिन्वाणः अमुमादित्यं प्रत्यक्षेण कमग्निञ्चिनुते नासिकेतमग्निञ्चिन्वाणः प्राणान् प्रत्यक्षेण कमग्निञ्चिनुते चातुर्होत्र्यमग्निञ्चिन्वाणः ब्रह्म प्रत्यक्षेण कमग्निञ्चिनुते वैश्वसुजमग्निञ्चिन्वाणः शरीरं प्रत्यक्षेण कमग्निञ्चिनुते उपानुवाक्यमासुमग्निञ्चिन्वाणः इमान् लोकान् प्रत्यक्षेण कमग्निञ्चिनुते इममारुणकेतुकमग्निञ्चिन्वाण इति य एवासौ यतश्चामुतश्च व्यतीपाति तमिति यो अग्नेर्मुतूया वेधां मिथुनवान् भवति आपो वा अग्नेर्मुथूयाः मिथुनवान् भवति य एवं वेधाम् आपो वा इदमासंसलिलमेवां स प्रजापतिरेकपुष्करपर्णे समभवतु तस्यान्तर्मनसि कामः समवर्ततां यदगुं सृजेह्यमिति तस्माद्यत्पुरुषो मनसाभिगच्छति तद्वाचा वदति तत्कर्मणा करोति तदेषाभ्यनुक्तां कामस्तदग्रे समवर्तताधिं मनसो रेतप्रथमय्यदासीतु सतो बन्धुमसति निरविन्दन् हृदिप्रतिस्या कवयो मनीषेति उपैनन्तदुपणमति यत्कामो भवति एवं वेदां सतपोतप्यतां सतपस्तप्त्वा शरीरमधूनुतां तस्य यन्मागुं समासीतु ततो ऋणाक्केतवो वातरशनार्षयवदतिष्ठन् ये नखाः ते वैखानसाः ये वालाः ते वालकिल्याः यो रसः सोपाम् अन्तरतः कूर्मं भूतगुं सर्पन्तं तमब्रवीतु मम वैत्नुग्मागुंसां समभूतुं नेत्यब्रवीतुं पूर्वमेवाहमिहासमिति तत्पुरुषस्य पुरुषत्वं सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपातं भूत्वोदतिष्ठतु तमब्रवीतं त्वं वै पूर्वगुं समभूः त्वमिदगुं पूर्वं कुरुष्वेति सयितादायापः अञ्जलिना पुरस्तादुपादधातु एवाह्ये वेति तत आदित्यवुदतिष्ठतु सा प्राचीदिखुम् अदारुणकेतुर्दक्षिणत उपादधातु एवाह्यग्न इति ततो वा अग्निरुदतिष्ठतु सा दक्षिणादिखुम् अदारुणकेतुः पश्चादुपादधातु एवाहि वायो इति ततो वायुरुदतिष्ठतु सा प्रतीचीधिकुम् अदारुणकेतुरुत्तरत उपादधातु एवाहि इन्द्रेति ततो वा इन्द्रवुदतिष्ठतु सोदीचीधिकुम् अदारुणकेतुर्मध्य उपादधातु एवाहि पूषन्निति ततो वै पूषोदतिष्ठतु सेयन्धिकुम् अदारुणकेतुरुपरिष्ठादुपादधातु एवाहि देवा इति ततो देवमनुष्या पितरः गन्धर्वाप्सश्चोदतिष्ठन्नु सोर्ध्वाधिकुं या विप्रुषो विपरापतन्नु ताभ्योऽसुरा रक्षागुंसि पिशाचाश्चोदतिष्ठन्नु तस्मात्ते पराभवन् विप्रद्बोहिते समभवन् तदेषाभ्यनुक्ताम् आपोहयद्बृहतिर्गर्भमायन्नु दक्षं दधाना शयनयन्ति स्वयंभुम् दक्षं ददाना जनयन्ते स्वयंभुम् तत इमेऽद्य सृज्यन्त सर्गाः अद्भ्यो वा इदगुं समभूः तस्मादिदगुं सर्वं ब्रह्म स्वयंविति तस्मादिदगुं सर्वगुं शिथिलमिवा ध्रुवमिवा भवतु प्रजापतिर्वा वदतु आत्मनात्मानं विधाय तदेवानुप्राविशतु तदेषाभ्यनुक्तां विदाय लोकान् विदाय भूतानि विदाय सर्वा प्रदिशो दिशश्च प्रजापति प्रथमजारुतस्याम् आत्मनात्मानमभिसंविवेशेति सर्वमेवेदमाप्त्वा सर्वमवरुध्यां तदेवानुप्रविशतु य एवं वेदां
चतुष्टय्य आपो गृह्णाति चत्वारि वा अपागुं रूपाणि मेघो विद्युतो स्तनयुत्नुर्वृष्टिः तान्वेवावरुन्धे आतपतिवर्षा गृह्णाति ता पुरस्तादुपददाति एता वै ब्रह्मवक्षस्य आपः मुखत एव ब्रह्मवक्षसमवरुन्धे तस्मान्मुखतो ब्रह्मवक्षसितरः कूप्या गृह्णाति ता दक्षिणत उपदधाति एता वै तेजस्विनीरापः तेज एवास्य दक्षिणतो दधाति तस्माद्दक्षिणोर्धस्तेजस्वितरः स्थावरा गृह्णाति ताः पश्चादुपदधाति प्रतिष्ठिता वै स्थावराः पश्चादेव प्रतितिष्ठति वहन्तिर्गृह्णाति तावुत्तरत उपदधाति ओजसा वा एता वहन्तिरिवोद्गतिरिव आकूजतिरिव धावन्तीः ओज एवास्योत्तरतो दधाति तस्मादुत्तरोद्धवोजस्वितरः संभार्या गृह्णाति तामद्य उपदधाति इयं वै संभार्याः अस्यामेव प्रतितिष्ठति पल्वल्या गृह्णाति ता उपरिष्टादुपाददाति असौ वै पल्वल्याः अमुष्यामेव प्रतितिष्ठति दिक्षुपदधाति दिक्षु वा आपः अन्नं वा आपः अद्यो वा अन्नं जायते यदेवाद्योऽन्नं जायते तदवरुन्धे तं वा एतमरुणा केतवो वातरशनार्षयो चिन्वन्नु तस्मादारुणकेतुकः तदेशाभ्यनोक्तां केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतदाहि समाहितासो सहस्रदाय समिति शतसश्चैव सहस्रश्च प्रतितिष्ठति य एतमग्निं चिनुते य उचैनमेवं वेधा जानुदग्निमुत्तरवेदें खात्वा अपां पूरयति अपागुं सर्वत्वायां पुष्करपर्णगुं रुक्मं पुरुषमित्युपदधाति तपो वै पुष्करपर्णं सत्यगुं रुक्मः अमृतं पुरुषः एतावद्वास्ति यावदेततो यावदेवास्ति तदवरुन्धे कूर्ममुपदधाति अपामेवमेतमवरुन्धे अदो स्वर्गस्य लोकस्य समष्ट्यै आपमापामपः सर्वाः अस्मादस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च सहसञ्चस्करद्दिया इति वायुवस्वारश्मिपतयः पृणच्छिद्रं पृणां यास्तिस्सत्परमजाः इन्द्रघोषावो वसुभिरेवाह्येवेति पंचचतुपदधाति पाङ्क्तोऽग्निः यावानेवाग्निः तञ्चिनुते लोकं प्रणयाद्वितीयामुपदधाति पंचपदा वै विराट् तस्या वा इयं पादः अन्तरिक्षं पादः द्यौः पादः दिशः पादः परोरजाः पादः विराज्येव प्रतितिष्ठति य एतमग्निं चिनुते य उचैनमेवं वेधा अग्निं प्रणीयोपसमाधाय तमभितयेता अभीष्टका उपदधाति अग्निहोत्रे दर्शपूर्णमासयोः पशुबन्धे चातुर्मास्येषु अदो आहुः सर्वेषु यज्ञक्रतुस्विति अतः स्माहारुणस्वायम्भुवः सावित्रः सर्वोऽग्निरित्यनुषङ्गं मन्यामहे नाना वा एतेषां वीर्याणि कमग्निं चिनुते क्षत्रियमग्निं चिन्वाणः कमग्निं चिनुते सावित्रमग्निं चिन्वाणः कमग्निं चिनुते नाचिकेतमग्निं चिन्वाणः कमग्निं चिनुते चातुर्होत्रयमग्निं चिन्वाणः कमग्निं चिनुते वैश्वसुजमग्निं चिन्वाणः कमग्निं चिनुते उपानुवाक्यमासुमग्निं चिन्वाणः कमग्निं चिनुते इममारुणकेतुकमग्निं चिन्वाण इति वृषा वा अग्निः वृषाणो सग्गुस्पालयेतु हन्येतास्य यज्ञः तस्मान्नानुसज्यः सोत्तरवेदसु क्रतुचिन्वीतां
उत्तरवेद्याह्यग्निश्चीयते प्रजाकामश्चिन्वीतां प्राजापत्यो वा एषो अग्निः प्राजापत्या प्रजाः प्रजावान् भवति य एवं वेदां पशुकामश्चिन्वीतां संज्ञानं वा एतत्पशूनां यदापहां पशूनामेव संज्ञाने अग्निञ्चुनुते पशुमान् भवति य एवं वेदां वृष्टिकामश्चिन्वीताम् आपो वै वृष्टिः पर्जन्यो वर्षुको भवति य एवं वेदाम् आमया वीचिन्वीताम् आपो वै भेषजं भेषजमेवास्मै करोति सर्वमायुरेति अभिशरगश्चिन्वीतां वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रहरतीं स्तृणुत येनं तेजस्कामो यजस्कामः ब्रह्मवर्चसकामस्वर्गकामश्चिन्वीताम् एतावद्वा वा आस्तिं यावदेततु यावदेवास्तिं तदवरुन्धे तस्यैतद्व्रतं वरुषति न दाभेतु अमृतं वा आपः अमृतस्यानन्तरित्यै नाप्सुमोऽत्र पुरीशं कुर्यातु न निष्ठीवेतु न विवसन स्नायात् गुह्यो वा एषो अग्निः एतस्याग्निर्नतिदाहाय न पुष्करपर्णानि हिरण्यं वादितिष्ठेतु एतस्याग्निर्नव्यारोहाय न कूर्मस्यास्नीयात् नोदकस्याघातुकान्येन मोदकानि भवन्ति अघातुका आपः य एतमग्निं चिनुते य उचैनमेवं वेधाम् इमानुकं भुवनाशेषधेमां यन्द्रश्च विश्वेश देवाः यज्ञं च नस्त्वन्वं च प्रजां च आदित्यैरिन्द्रः सह शेषधातुम् आदित्यैरिन्द्रः सगणो मरुद्भिः अस्माकं भूत्वविता तनूनाम् आप्लवस्व प्रप्लवस्व आण्डी भवजमामुहुः सुखादेन्दुःखनिधनां प्रतिमुञ्चस्व स्वां पुरं मरीचयस्वायं भुवाः ये शरीराण्यकल्पयन्नु ते देहं कल्पयन्तु माह्यतेक्यास्मतीरिषतु उत्तिष्ठतमा स्वप्ताम् अग्निमिच्छध्वं भारताः राज्ञः सोमस्य तुप्तासः सूर्येण सयुजोषसः युवासुवासाः अस्ताचक्रानवद्वाराम् देवानां पौरयोध्यां तस्यागुं हिरण्मयकोशः स्वर्गो लोको ज्योतिषावृतः यो वैतां ब्रह्मणो वेदाम् अमृतेनावृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुक्केट्यं प्रजां ददुः विभ्राजमानागुं हरिणीं यशसा सम्परिवृतां पुरगुं हिरण्मयीं ब्रह्मां विवेश पराजितां पराङ्गेत्यज्यामयीं पराङ्गेत्यनासिकीं यः चामुत्र चान्वेतीं विद्वान् देवासुरानुभयानुं यत्कुमारी मन्द्रयते यद्योषिद्यत्प्रतिव्रताम् अरिष्टै यत्किञ्च क्रियते अग्निस्तदनुवेदतीम् अश्रुतासश्रुतासश्च यज्वानो येऽप्ययज्वनः स्वर्यन्तो नापेक्षन्ते इन्द्रमग्निं च ये विदुः सिकताय वसयन्ति रश्मिभिः समुदीरिताः अस्माल्लोकादमुस्माश्च ऋषिभिरदात् पृश्निभिम् अपेतवीतविससर्पतातः एतस्तपुराणाये च नूतनाः अहोभिरद्भिरक्तुभिर्व्यक्तं यमो ददात्तवसानमस्मै नृमणन्तु नुपात्वर्यः अकृष्टाये च कृष्टजाः कुमारीषु कनीनीषु जारिणीषु शयेहिताः रेतपीता आण्डपीताः अंगारेषु शयेहुताः उभयान् पुत्रपौत्रकान् युवेहं यमराजगान् शतमिन्नु शरदः अदो यद्ब्रह्म विलभं पितॄणाञ्च यमस्य च वरुणस्याश्विनोरग्नेः मरुताञ्च विहायसां कामप्रयवणं मे अस्तु सह्येवास्मि सनातनः इति नाको ब्रह्मिश्रवो रायोधनं पुत्रानापो देवीरिहायितां ऋषीर्ष्णीं गुद्रशीर्ष्णीं च अपेतो निरृतिगुंहतः परिबाधग्श्वेतकुक्षं निजगगुं सबलोदरं सतान्वाच्यायया सह अग्नेनासय सन्दृशः ईर्ष्यासूये बुभुक्षां
मन्युं कृत्याञ्च दीधिरे मन्युं कृत्याञ्च धीधिरे रदेन किगुं सुकावताम् अग्नेनासय सन्दृशः पर्जन्याय प्रगायतां दिवस्पुत्राय मीरुषे स नो यवसमिच्छतु इदं वश पर्जन्याय स्वराजे हृदो अस्त्वन्तरं तद्युयोतां मयो भूर्वातो विश्वकृष्टयः सन्त्वस्मे अपि सुपिप्पलावोषधीर्देवगोपाः यो गर्भमोषधीनां गवां कृणोत्यर्हतां पर्जन्यपुरुषीणाम् पुनर्मामयद्विन्द्रियं पुनरायुः पुनर्भगः पुनर्ब्राह्मणमयितु मां पुनर्द्रविणमयितु मां यन्मेद्यरेत पृथिवीमस्कानो यदोषधीरप्यसरद्यदापः इदं तत्पुनरादधे दीर्घायुत्वाय वक्षसे यन्मे रेत प्रशिष्यते यन्म आजायते पुनः तेन माममृतं कुरु तेन सुप्रजसं कुरु अद्यस्तिरोदा जायतां तव वैश्रवणः सधां तिरोदेहि सपत्नान्नः ये अपोस्न्यन्ति केचन त्वाष्ट्रीमायां वै श्रवणः रदगुं सहस्रबन्धुरं पुरश्चक्रगुं सहस्रास्वम् आस्तायाहिनो बलिं यस्मै भूतानि बलिमावहन्ति धनङ्गावो हस्तिहिरण्यमस्वानो असामसुमतौ यज्ञुयस्यां श्रियं बिभ्रतोन्नमुखीं विराजं सुदर्शने चक्रौञ्चे च मैनागे च महागिरौ सतद्वाट्टारगमन्तां सगुंहार्यन्नगरन्तवाम् इति मन्त्राः कल्पोतवोर्ध्वं यदि बलिगुं हरेतु हिरण्यनाभये वितुदये कौबेरायायं बलिः सर्वभूताधिपतये नम इति अदबलिगुं हृत्वोपतिष्ठेतां क्षत्रं क्षत्रं वै श्रवणः ब्राह्मणा वयग्स्मः नमस्ते अस्तु मामाहिगुंसीः अस्मात् प्रविश्यान्नमद्धीतिं ततम् अततमग्निमादधीतां यस्मिन्नेतत्कर्म प्रयुञ्जीतां तिरोधा भूः तिरोधा भुवः तिरोधा स्वः तिरोधा भूद्भुवः स्वः सर्वेषां लोकानामाधिपत्ये सीदेतिम् अततमग्निमिन्धीतां यस्मिन्नेतत्कर्म प्रयुञ्जीतां तिरोधा भुवः स्वाहा तिरोधा भुवः स्वाहा तिरोधा स्वस्वाहा तिरोधा भूद्भुवस्व स्वाहा यस्मिन्नस्य काले हर्वा आहुतिर्होता भवेयुः अपि ब्राह्मणमुखीनाः तस्मिन्नह्नः काले प्रयुञ्जीतां परस्सुप्तजनाद्वेपि मा स्म प्रमाद्यन्तमाध्यापयेतु सर्वार्धाः सिद्ध्यन्ते एवं वेदां क्षुद्यन्यतमजानतां सर्वार्धान् सिद्ध्यन्ते यस्ते विघातुको भ्राता ममान्तर्हृदये स्थितः तस्मा इममग्रपिण्डं जुहूति समेर्धान्मा विवधीतुं मयि स्वाहा राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः केतवो अरुणासश्च ऋषयो वातरशनाः प्रतिष्ठागुं शतदाहि समाहितासो सहस्रधायसं शिवानस्यन्तमा भवन्तु दिव्या आपवोषधयः सुमृडीका सरस्वती माते व्योमसन्दृशीं संवत्सरमेतद्व्रतञ्चरेतु द्यौवामासौ नियमः समासेन तस्मिन्नियमविशेषाः त्रिसवणमुदकोपस्पर्शीं चतुर्दकालपाणवक्षस्यात् अहरहर्वा वैक्षमस्नीयात् औदुम्बरीभिः समिग्निरग्निं परिचरेतु पुनर्मामयत्विन्द्रियमित्येतेनानुवाकेन उद्धृतपरिपूताभिर्दिक्कार्यं कुर्वीताम् असञ्चयवान् अग्नये वायवे सूर्याय ब्रह्मणे प्रजापतये चन्द्रमसे नक्षत्रेभ्यः ऋतुभ्यः संवत्सराय वरुणायारुणाहेतिव्रतहोमाः प्रवर्घ्यवदादेशः अरुणाक्षाण्डऋषयः अरण्ये धीरन्नं
भद्रं करिणेभिर्दित्वे च पित्वा महानाम्नि वृदककुं सग्गस्पर्श्यां तमाचार्यो दध्यातुं शिवानस्यन्तमेत्योषधीरा लभते सुमृडीकेति भूमिं एवमपवर्गे धेनुर्दक्षिणां कगुं संवासक्षक्षौमम् अन्यद्वा शुक्लं यथा शक्तिवाम् एवग्गस्वाध्यायधर्मेण अरण्येधीतं तपस्वी पुण्यो भवति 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 भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः विसेम देवहितै यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः।